स्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रजितानेभ्यश्च वो नमो नमः आयश्चभ्यो विस्तृजद्भ्यश्च वो नमो नमस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमसोभ्यो जागभ्यश्च वो नमो नमोदिष्टभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमस्येभ्यो अश्वदिभ्यश्च वो नमः नमः व्यादिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्तकं हतेभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छवतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यिष्टेभ्यो निशातेभ्यश्च वो नमो